श्रीगुरुभ्यो नमः शरीरं सुरूपं तदा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतत्ति जातम् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किं षडङ्गादिवेदो तत मुकेशास्त्रविद्या कवित्यादिगत्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किं विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्या मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तत् किं तत् किं तत् किं तत् किं तत क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तत् किं तत् किं तत् किं ततः किम् तत किम, तत किम, तत किम, तत किम। यशो मे गतं दिक्षुदानाप्रतापात् जगत्यस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं तत् किं तत् किं न भोगे न योगे न वा वाजिराजो न कान्तामुखे नैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं तत् किं तत् किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न तेः मनोवर्तते मे त्वनर्के मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं तत् किं तत् किं तत् किं गुरोरष्टकं यः पठेत् पुण्यते हि यतिर्भुपतिर्ब्रह्मचारी चगेहि लभे वाञ्छिता पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनु Yes, yeah, no